ॐ श्रीराम वरदराय नमः। ॐ बलवाने नमः। ॐ दुर्गयाशक्तमानुराय नमः। ॐ खड्गधारिणे नमः। ॐ खड्गधारिणे नमः। ॐ करसार सन्मध्य कस्तूर तिलकोज्ज्वलाय नमः। ॐ जगन्मङ्गलदायकाय नमः। ॐ चिन्मयाय नमः। ॐ परमार्थप्रदायकाय नमः। ॐ श्रीमते नमः। ॐ परब्रह्मणे नमः। ॐ जगदीश्वराय नमः। नानापुष्पार्थनान् समर्पयामि। ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभूतात् हितप्रदायै नमः। ॐ शुद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाचे नमः। ॐ पद्मालयायै नमः। ॐ पद्मायै नमः। ॐ सुधायै नमः। ॐ स्वाहायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मये नमः। ॐ लक्ष्मी नमः। ॐ नित्यपुष्पाय नमः। ॐ विभावर्यै नमः। ॐ आदित्ये नमः। ॐ दित्ये नमः। ॐ दीप्ताय नमः। ॐ वसुधायै नमः। ॐ वसुधारण्ये नमः। ॐ कमलाय नमः। ॐ कान्ताय नमः। ॐ कामाक्षे नमः। ॐ क्रोधसम्भवाय नमः। अनुग्रहप्रदाय नमः। ॐ बुद्धये नमः। वनकाय नमः। हरिवल्लभाय नमः। ॐ अशोकाय नमः। मृदाय नमः। दीप्ताय नमः। लोकशोकविनाशिन्ये नमः। धनमयाय नमः। करुणाय नमः। लोकमात्रे नमः। पद्मप्रियाय नमः। पद्महस्ताय नमः। ॐ पद्माक्षे नमः। पद्मसुन्दराय नमः। पद्मोद्भवाय नमः। पद्ममुखे नमः। ॐ पद्मनाभप्रियाय नमः। रमाय नमः। पद्ममालाधराय नमः। देवी नमः। ॐ पद्मिन्ये नमः। पद्मगन्धिन्ये नमः। पुण्यगन्धाय नमः। प्रसन्नाय नमः। प्रसन्नाभिमुख्ये नमः। प्रभाय नमः। चन्द्राय नमः। चन्द्रवदनाय नमः। चन्द्रहोदरीय नमः। चन्द्रभुजाय नमः। चन्द्ररूपाय नमः। ॐ इन्दिराय नमः। इन्दुशीतलाय नमः। प्राय।